हरि ओं प्रिय छात्राः विद्यागमयोजनायाः संवेदकक्षा प्रचलति भवन्तः सर्वे जानन्ति। अद्य वयं दशमी कक्षायाः संस्कृतपद्यभागं पश्यामः। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम्। प्रिय छात्राः, मारुतेः महिमा इति पद्यभागः अवधिद्वयं स्वीक्रियते। अद्य केचन श्लोकाः पाठ्यन्ते, पुनः द्वितीय अवधौ अन्ये केचन श्लोकाः पाठ्यन्ते। पश्यन्तु, श्रीरामस्य भक्तः मारुतिः, वयं सर्वे जानीमः। इदानीं मारुतेः श्लोकः एवं वर्तते, पश्यामः। बुद्धिर्बलं यशो धैर्यं निर्भयत्वम् अरोगिता अजाड्यं वाक्पटुत्वञ्च हनुमत्स्मरणात् भवेत् इति प्रसिद्धः श्लोकः। यः रामभक्तस्य मारुतेः स्मरणं करोति तस्य बुद्धिवर्धनं भवति, शक्तिः वर्धते, धैर्यं वर्धते, एवमेव भयमेव न भवति, एवम् अनारोग्यं नश्यति, नाम सः सर्वदा आरोग्यं लभते, तत्र आलस्यम् अपगच्छति, एवं वाग्मी भवति, वाक्पटुता सिद्ध्यति। अतः सर्वदा मारुतेः स्मरणं कुर्मः, आञ्जनेयस्य स्मरणं कुर्मः, तेन एतत् सर्वं सिद्ध्यति। प्रिय छात्राः, अग्रे पश्यामः। श्रीरामस्य भक्तः मारुतिः आञ्जनेयः इत्यपि कथ्यते। पश्यन्तु, कथा संदर्भः नाम वयं सर्वे जानीमः, भारतीयपरम्परा श्रेष्ठा वर्तते। अस्माकं प्राचीनसंस्कृतिः सर्वैः अनुसृयमाणा अस्ति। किमर्थं तथा सर्वत्र प्रसिद्धा अस्ति अस्माकं संस्कृतिः? तत्र मूलाधारः कः इति चेत् रामायणं, महाभारतम्, 18 पुराणानि एवं विविधाः श्रेष्ठाः ग्रन्थाः सर्वदा एतदेव प्रतिपादयन्ति। अस्माकं प्राचीनतमसाहित्यं यदस्ति तत्र श्रेष्ठसंस्कृतिः प्रतिपादिता। श्रीमद्रामायणं केन विरचितम्? आदिकविना वाल्मीकिना विरचितम्। अहोभाग्यं, श्वः एव वाल्मीकिजयन्ती आचरणं सर्वत्र प्रचलति। आदिकविः वाल्मीकिः, सः रामायणग्रन्थं रचयामास। अग्रे पश्यामः। प्रिय छात्राः, श्रेष्ठाः ग्रन्थाः एवं अस्माकं साहित्ये यथेष्टम् उपलभ्यन्ते। रामायणं, महाभारतम्, उपनिषदः, पुराणानि भवन्तः सर्वे जानन्ति। विविधकक्षासु अस्य समालोचनं कृतमस्ति। परिचयः सद्यः एव प्राप्तः अस्ति। समीचीनं। श्रीमद्रामायणस्य उत्तरकाण्डतः अयं पद्यभागः उद्धृतः वर्तते। रामायणे 7 काण्डाः सन्ति। अध्यायस्य काण्ड इति शब्दः प्रयुज्यते। 7 काण्डाः नाम 7 अध्यायाः सन्ति। श्रीरामचन्द्रः रावणादीनां संहरणं कृत्वा यदा अयोध्याम् आगच्छति तदा तस्य राज्याभिषेकः सुसंवृत्तः। तदवसरे सर्वाभ्यः दिग्भ्यः ऋषिवरेण्याः समागताः। प्रभु श्रीरामचन्द्रः, तस्य पट्टाभिषेकः इत्युक्ते कः न इच्छति? सर्वे अहमहमिकया तत्र आगच्छन्ति, अयोध्याम् आगच्छन्ति। तत्र अगस्त्यमुनिः अपि अन्यतमः श्रेष्ठः मुनिवरेण्यः अगस्त्यमुनिः। रामः अगस्त्यमुनिमुद्दिश्य एवं पृच्छति, आचार्य गुरो, हनुमतः शौर्यधैर्यादिगुणविषये किञ्चित् विवरणं यच्छति वा इति पृच्छति। तदा अगस्त्यमुनिः अस्तु इति अङ्गीकृत्य हनुमतः जन्मवृत्तान्तम् एवं निरूपयति। पश्यतु, अगस्त्यमुनिः विराजते। तत्र रामभक्तः हनुमतः चित्रं पश्यन्तः स्मः। तदा अगस्त्यमुनिः हनुमतः उत्पत्तिकथां, तस्य बाल्यवृत्तान्तञ्च अवर्णयत्। स च प्रसङ्गः अत्र वर्णितः। कविः सर्वदा
कथावस्तु किमपि उद्दिश्य काव्यं रचयति। अत्रत्य कथावस्तु किम् इति चेत् हनुमतः जन्मवृत्तान्तः, आञ्जनेयस्य जन्मवृत्तान्तः। अवगतं वा छात्राः? यत्र शक्यं कृपया लिखन्तु। कविकाव्यविचारः। कवेः नाम वाल्मीकिः। तमसा नदीतीरे अस्य आश्रमः। प्रियछात्राः, कवेः नाम वाल्मीकिः, देशः तमसा नदीतीरस्य आश्रमः, कालः क्रिस्ताब्दात् पूर्वं, कृतिः रामायणं, पिता प्रचेताः। अस्य विषये प्रशंसावाक्यम् एवमस्ति, आदिकविः वाल्मीकिः। आदिकाव्यं श्रीमद् रामायणम्, आदिकविः वाल्मीकिः। अर्थः अवगतः? समीचीनम्। अग्रे पश्यामः। प्रथमः श्लोकः एवमस्ति, सूर्यदत्तवरस्वर्णः सुमेरुर्नाम पर्वतः, यत्र राज्यं प्रशास्त्यस्य केसरी नाम वै पिता। अत्रत्य महाराजः कः? केसरी इति। सः राज्यं प्रशास्ति। यदा पद्यं श्रूयते तत्र पदच्छेदः, अन्वयः, अन्वयार्थः, अपि च तात्पर्यकथनं, व्याकरणांशाः एवं पञ्चविधाः भवन्ति। वयं संक्षिप्तरूपेण यावत् शक्यं विवरणं यच्छन्तः अग्रे गच्छामः। अत्र प्रशास्ति इति क्रियापदमस्ति। कः प्रशास्ति? केसरी प्रशास्ति। सः कस्य पिता? आञ्जनेयस्य पिता अस्ति। अग्रे तात्पर्यं पश्यामः। ಪ್ರಿಯಛಾತ್ರಾಹ, ಸೂರ್ಯದೇವನ ವರದಿಂದ ಸುವರ್ಣಮಯವಾಗಿರುವ ಸುಮೇರು ಎಂಬ ಹೆಸರಿನ ಪರ್ವತ ಇದೆ. ಆ ಪರ್ವತದಲ್ಲಿ ಕೇಸರಿ ಎಂಬ ಹೆಸರಿನ ಹನುಮಂತನ ತಂದೆಯು ರಾಜ್ಯಭಾರವನ್ನು ಮಾಡುತ್ತಿದ್ದನು. ವ್ಯಾಕರಣಾಂಶಾಃ ಕೆ? ಸಾಮಾನ್ಯತಃ ವಯಂ ಪಶ್ಯಾಮಃ ಸಮಾನಾರ್ಥಕ ಪದಾನಿ, ವಿರುದ್ಧಾರ್ಥಕ ಪದಾನಿ, ಸಂಧಿಃ, ಸಮಾಸಃ, ಕಾರಕಂ, ವಾಕ್ಯರಚನಾ, ಪ್ರಯೋಗಃ, ಅಲಂಕಾರः, ಛಂದः, एते सर्वे व्याकरणांशाः भवन्ति. प्रियछात्राः, गद्यं पश्यामः, पद्यभागं पश्यामः. वयम् एतेषु विषयेषु अवधानं दत्वा अग्रे गच्छामः. भाषाभ्यासः सहजतया वर्धते. स्वर्णः इत्यस्य सुवर्णं कनकम् इति समानार्थकपदं, पर्वतः अद्रिः अचलः, पिता इत्यस्य जनकः. अत्र संधिः कश्चन अस्ति. सुमेरुः प्लस् नाम सुमेरुर्नाम, विसर्गस्य रेफादेश संधिः. इदानीमेव पठितमस्ति भवद्भिः विसर्गसन्धिः. तत्र चत्वारः प्रकाराः, तेषु अन्यतमः विसर्गस्य रेफादेशः. अग्रे गच्छामः. प्रियछात्राः, पश्यन्तु अग्रिमः श्लोकः. तस्य भार्या बभूवेष्टा ह्यञ्जनेति परिश्रुता, जनयामास तस्यां वै वायुरात्मजमुत्तमं. पश्यतु, महाराजस्य राज्ञी काचिदस्ति. तस्याः नाम अञ्जनादेवी. तस्याः गर्भे एकः शिशुः जन्म प्राप्तवान्. स एव मारुतिः, आञ्जनेयः. तस्य भार्या, कस्य भार्या? केसरिणः भार्या. बभूव, अंजना इति परिश्रुता बभूव. बभूव इत्यस्य लिट्लकारः, जनयामास अत्रापि लिट्लकारः. आहत्य तात्पर्यं पश्यामः. प्रियछात्राः, आ ಕೇಸರಿಗೆ ಅಂಜನಾ ಎಂಬ ಹೆಸರಿನ ಪ್ರಿಯಪತ್ನಿ ಇದ್ದಳು. ಅವಳಲ್ಲಿ ವಾಯುದೇವನು ಶ್ರೇಷ್ಠನಾದ ಆಂಜನೇಯನೆಂಬ ಮಗನನ್ನು ಪಡೆದನು. ತರ್हि ವ್ಯಾಕರಣವಿಚಾರಾः के? भार्या इत्यस्य पत्नी इति समानार्थकपदं, द्वितीया, सहधर्मिणी इत्यादि पदानि सन्ति. परिश्रुता अस्य प्रसिद्धा इत्यर्थः. आत्मजः अस्य समानार्थकपदं पुत्रः, सुतः, तनयः, आत्मजः एवमस्ति. बभूव अस्य लकारः कः? लिट्लकारः, प्रथमपुरुषः, एकवचनं. दशलकाराः सन्ति, भवन्तः जानन्ति क्रियापदविषये. अग्रिमश्लोकं पश्यामः. शालिशूकनिभाभासं प्रासूतेमं तदाञ्जना, फलान्याहर्तु कामा वै निष्क्रान्ता गहने वरा.
इति तृतीयश्लोकः अत्र विराजते। पश्यतु, फलानि खादितुं तत्र सन्दर्भः आगतः, अरण्यप्रदेशः। माता फलानि आहर्तुं वनं गतवती। कुत्र गतवती? वनं गतवती। शालिशूकनिभाभासं प्रासूत इमं तदा अंजना। प्रासूत नाम जन्म दत्तवती इत्यर्थः। सः आञ्जनेयः शिशुः जन्म प्राप्तवान्। प्रासूत, प्र इति उपसर्गः, प्रसूते इति लट्लकारे, लङ्लकारस्य क्रियापदं प्रासूत। अंजनादेवी जन्म, शिशवे जन्म दत्तवती इत्यर्थः। समीचीनं। फलानि आहर्तुकामा निष्क्रान्ता। कुत्र निष्क्रान्ता? वनं गतवती। कुत्र गतवती? वनं गतवती। ज्ञातं खलु? पश्यामः, तात्पर्यम् एवमस्ति। ಭತ್ತದ ತೆನೆಯಂತೆ ಹಳದಿ ಬಣ್ಣದ ಕಾಂತಿಯಿಂದ ಕೂಡಿದ ಮಗನನ್ನು ಪಡೆದ ಶ್ರೇಷ್ಠಳಾದ ಅಂಜನಾದೇವಿಯು ಒಂದು ದಿನ ಹಣ್ಣುಗಳನ್ನು ತರುವುದಕ್ಕೋಸ್ಕರ ಕಾಡಿಗೆ ಹೋದಳು. तर्हि अत्र व्याकरणविचाराः के सन्ति पश्यामः। वरा इत्यस्य श्रेष्ठा इति समानार्थकपदं। फलान्याहर्तुकामा, अत्र सन्धिः एवं वर्तते, फलानि प्लस् आहर्तुकामा यण् सन्धिः। यण् सन्धेः नियमः भवन्तः जानन्ति। यत्र यवरल इति वर्णाः दृश्यन्ते तत्र सर्वत्र यण् सन्धिः भवति, भवन्तः जानन्ति। स्वरसन्धेः प्रकारः यण् सन्धिः। अग्रिमश्लोकः एवमस्ति, पश्यन्तु। एष मातुर्वियोगाच्च क्षुधया च भृशार्दितः रुरोद शिशुरत्यर्थं शिशुश्रवणे यथा। यदा माता फलानि आनेतुं वनं गतवती, इतोपि अर्भकः नाम शिशुः रोदनं करोति। माता कुत्र गतवती? किमर्थं रोदनं करोति शिशुः? बुभुक्षा जाता, क्षुधा जाता अस्ति, किमपि इच्छति शिशुः, आहारम् इच्छति, अतः रोदनं करोति। रुरोद लिट्लकार प्रथमपुरुष एकवचनं रूपं, रोदिति इति लटि रूपं भवति। शरवणे यथा इति कश्चन कार्तिकेयस्य षण्मुखस्य बाल्यप्रसङ्गः वर्णितः, उदाहरणार्थं स्वीकृतः। पुनः पश्यामः। एष मातुर्वियोगाच्च क्षुधया च भृशार्दितः रुरोद शिशुरित् अत्यर्थं शिशुः शरवणे यथा। तात्पर्यम् एवमस्ति प्रियछात्राः। ಆಗ ಬಾಲಕನಾದ ಆಂಜನೇಯನು ತಾಯಿಯನ್ನು ಕಾಣದೆ ಬಹಳ ಹಸಿವಾಗಿದ್ದರಿಂದ ದರ್ಭೆ ಹುಲ್ಲಿನ ಮಧ್ಯದಲ್ಲಿರುವ ಕಾರ್ತಿಕೇಯನಂತೆ ಜೋರಾಗಿ ಅಥವಾ ಗಟ್ಟಿಯಾಗಿ ಅಳತೊಡಗಿದನು. ಕಹ ಶಿಶುಃ ರೋದನಂ ಕರೋತಿ. तर्हि व्याकरणविचाराः के सन्ति अत्र पश्यामः। क्षुधा इत्युक्ते बुभुक्षा इत्यर्थः। रुरोद इति लिट्लकारस्य प्रथमपुरुषे एकवचनरूपं। मातुर्वियोगाच्च, अत्र सन्धिद्वयं वर्तते। मातुः प्लस् वियोगात् प्लस् च विसर्गरेफादेशसन्धिः ष्टुत्वसन्धिः। यदि परीक्षामध्ये एवं प्रश्नः दीयते तदा सन्धिद्वयमपि लेखनीयं। मातुः प्लस् वियोगात् प्लस् च विसर्गस्य रेफादेशसन्धिः ष्टुत्वसन्धिः। ज्ञातं खलु? स्वरसन्धिः, व्यञ्जनसन्धिः इति विसर्गसन्धिः इति वयं प्रकारत्रयं जानीमः। समीचीनं। पश्यतु अग्रिमः श्लोकः। तदोद्यन्तं विवस्वन्तं जपापुष्पोत्करोपमं ददर्श फललोभाच्च हि उत्पपातरविं प्रति ह्युत्पपातरविं प्रति। समीचीनं। पश्यतु, तत्र सूर्योदयः जायमानः अस्ति, किन्तु बालः शिशुः किं चिन्तयति? सूर्योदयमेव जपापुष्पमिव तत्र दृश्यते। अनन्तरं बालः फलमिव मत्वा तत्र गच्छति। शिशुः तत्र गच्छति। कुत्र? सूर्यः यत्र अस्ति, सूर्यमण्डलं यत्र अस्ति तत्र धावनं करोति आञ्जनेयः। किमर्थं? जपापुष्पमिव प्रतिभाति, तदेव फलमिति मत्वा सः अग्रे गतवान्, सूर्यं प्रति गतवान्। तात्पर्यम् एवमस्ति।
ಆ ಸಂದರ್ಭದಲ್ಲಿ ಬಾಲಕನಾದ ಆಂಜನೇಯನು ದಾಸವಾಳದ ಹೂವಿನಂತೆ ಕೆಂಪು ಬಣ್ಣದಿಂದ ಕೂಡಿ ಉದಯಿಸುತ್ತಿರುವ ಸೂರ್ಯನನ್ನು ನೋಡಿದನು. ಬಾಲಕನಾದ ಆಂಜನೇಯನು ಅದು ಹಣ್ಣೆಂದು ಭಾವಿಸಿ ಅದನ್ನು ಪಡೆಯಲು ಬಯಸಿ ಸೂರ್ಯನ ಕಡೆಗೆ ನೆಗೆದನು. ವ್ಯಾಕರಣಾಂಶ ಏವಂ ವರ್ತತೆ ಪ್ರಿಯ ಛಾತ್ರಾ ಜ್ಞಾತಂ ಖಲು. ವಿವಸ್ವಾನ್ ನಾಮ ಸೂರ್ಯ ತದಾ ಉದ್ಯಂತಂ ಇತಿ ಅಸ್ತಿ ತದೋದ್ಯಂತಂ ಗುಣಸಂಧಿಃ. ತದೋದ್ಯಂತಂ ಗುಣಸಂಧಿಃ. ಅಗ್ರೆ ಗಚ್ಚಾಮಃ. ಪಶ್ಯತು ಪ್ರಿಯ ಛಾತ್ರಾಃ, ಅಗ್ರಿಮಃ ಶ್ಲೋಕಃ ಏವಮಸ್ತಿ. ಬಾಲಾರ್ಕಾಭಿಮುಖೋ ಬಾಲೋ ಬಾಲಾರ್ಕ ಇವ ಮೂರ್ತಿಮಾನ್ ಗೃಹೀತು ಕಾಮೋ ಬಾಲಾರ್ಕಂ ಪ್ಲವತೇಂಬರಮಧ್ಯಗಃ. ಸಮೀಚೀನಂ. ಪಶ್ಯತು ಬಾಲಾರ್ಕಾಭಿಮುಖೋ ಬಾಲೋ ಬಾಲಾರ್ಕ ಇವ ಮೂರ್ತಿಮಾನ್ ಗೃಹೀತು ಕಾಮೋ ಬಾಲಾರ್ಕಂ ಪ್ಲವತೇಂಬರಮಧ್ಯಗಃ. ಯದಾ ಸೂರ್ಯೋದಯಃ ಭವತಿ ಏಷಃ ಶಿಶುಃ ಏವಂ ಚಿಂತಯತಿ. ನಾಮ ಆಂಜನೇಯಃ ಏವಂ ಚಿಂತಿತವಾನ್. ಬಾಲಾರ್ಕಃ ನಾಮ ಇತೋಪಿ ಸೂರ್ಯೋದಯಃ ಯದಾ ಭವತಿ ಸಹ ಬಾಲ ಏವ, ಅತಃ ಬಾಲಾರ್ಕಃ ಇತಿ ಪದಂ ಪ್ರಯುಕ್ತಂ. ಏಷೋಪಿ ಬಾಲಃ ಶಿಶುಃ ಅತಃ ಬಾಲಾರ್ಕಂ ಪ್ಲವತೇಂಬರಮಧ್ಯಗಃ. ಬಾಲಾರ್ಕ ಇವ ಮೂರ್ತಿಮಾನ್ ನಾಮ ಆಂಜನೇಯಃ ಶಿಶುಃ ತಂ ಗ್ರಹೀತುಂ ಸೂರ್ಯಮೇವ ಗ್ರಹೀತುಂ ಅಂಬರमध्ये ಪ್ಲವತೆ ನಾಮ ತತ್ರ ಸಹ ಗಚ್ಚತಿ ಇತಿ ಅರ್ಥಃ. ಧಾವನಂ ಕರೋತಿ. ಪ್ರಿಯ ಛಾತ್ರಾಃ, ತಾತ್ಪರ್ಯಂ ಏವಮಸ್ತಿ. ಉದಯಿಸುತ್ತಿರುವ ಬಾಲಸೂರ್ಯನಿಗೆ ಅಭಿಮುಖನಾಗಿ ಆಕಾಶದಲ್ಲಿ ಸಾಗುತ್ತಿರುವಾಗ ಬಾಲಸೂರ್ಯನಂತೆ ಇರುವ ಬಾಲಕ ಆಂಜನೇಯನು ಬಾಲಸೂರ್ಯನನ್ನು ಹಿಡಿಯಲು ಬಯಸಿ ಪ್ಲವತೆ ಹಾರಿದನು. ಸಮೀಚೀನಂ. ಸಹ ಗ್ರಹೀತುಂ ಗಚ್ಚತಿ. ವ್ಯಾಕರಣಾಂಶಃ ಏವಂ ವರ್ತತೆ. ಅರ್ಕಃ ಇತ್ಯಸ್ಯ ಸೂರ್ಯಃ ಇತ್ಯರ್ಥಃ ಸಮಾನಾರ್ಥಕ ಪದಂ. ಬಾಲಾರ್ಕಃ ಇತ್ಯತ್ರ ಸವರ್ಣದೀರ್ಘಸಂಧಿಃ ಬಾಲ ಪ್ಲಸ್ ಅರ್ಕಃ. ಏವಮೇವ ದದರ್ಶ ಅತ್ರ ಲಿಟ್ಲಕಾರಃ ಪ್ರಥಮಪುರುಷ ಏಕವಚನಂ. ಪಶ್ಯತೀತಿ ಲಟ್ಲಕಾರಸ್ಯ ರೂಪಂ, ದೃಶ್ಯತಿ ಧಾತುಃ, ದದರ್ಶ ಇತಿ ಲಿಟ್ಲಕಾರಸ್ಯ ರೂಪಂ. ಅವಗತಂ ಪ್ರಿಯ ಛಾತ್ರಾಃ? ಸಮೀಚೀನಂ. ಅಗ್ರೆ ಪಶ್ಯಾಮಃ किमस्ति इति अग्रे पश्यामः. प्रिय छात्राः, अग्रिमः श्लोकः एवमस्ति. पश्यतु. शिशुरेष त्वदोषज्ञ इति मत्वा दिनेश्वरः कार्यं चात्र समायत्तमित्येवं न ददाह सः. प्रिय छात्राः, सूर्यस्य स्वभावः कः? उष्णस्वभावः. दहनक्रिया तस्मिन् अस्ति खलु. सूर्यः सर्वदा किं करोति? दहनं करोति. किन्तु शिशुः एषः तेन न दग्धः. नाम आञ्जनेयः न दग्धः प्रभाकरेण. किमर्थं, किं कारणं स्यात् इति चेत् इतोपि बालः अस्ति, दोषं न जानाति, अदोषज्ञः. मया किं क्रियमाणमस्ति इति सः न जानाति आञ्जनेयः. इति मत्वा दिनेश्वर नाम भास्करः न ददाह, दहनं न करोति. तथैव ततः तूष्णीं स्थितवान्, किमपि न कृतवान् इति तात्पर्यं. किमर्थं? तात्पर्यं पश्यामः. पश्यतु. तात्पर्यम् एवमस्ति. प्रिय छात्राः, ಇವನು ಬಾಲಕನಾದ ಆಂಜನೇಯನು ಯಾವುದೇ ದೋಷಗಳನ್ನು ತಿಳಿದಿಲ್ಲ, ಇವನಿಂದ ಮುಂದೆ ನಡೆಯಬೇಕಾದ ಕಾರ್ಯಗಳು ಅನೇಕ ಇವೆ ಎಂದು ಆಲೋಚಿಸಿ ಸೂರ್ಯನು ಈ ಬಾಲಕನನ್ನು ಸುಡಲಿಲ್ಲ. ವ್ಯಾಕರಣ ವಿಚಾರः एवमस्ति. ದಿನೇಶ್ವರः सूर्यः दिवाकरः प्रभाकरः दिनकरः. शिशुरेषः अत्र शिशुः प्लस् एषः विसर्गस्य रेफादेशसन्धिः. इत्येवं इति प्लस् एवं इत्येवं यण् सन्धिः एवमस्ति. पश्यन्तु. अग्रे गच्छामः. प्रिय छात्राः, एवमस्ति. यमेव दिवसं ह्येषः ग्रहीतुं भास्करं प्लुतः तमेव दिवसं राहुः जिघृक्षति दिवाकरं
तमेव दिवसं राहुः जिघृक्षति दिवाकरं। यस्मिन् दिने आञ्जनेयः सूर्यं ग्रहीतुं गतवान् तस्मिन्नेव दिने तस्मिन्नेव सन्दर्भे राहुः इति कश्चन तत्र आगतवान्। एवम् अत्र वर्णितम् अस्ति। नाम राहुः नवग्रहेषु अन्यतमः, सोऽपि तदा तदा सूर्यस्य ग्रहणं कर्तुं गच्छति स्म। तस्मिन्नेव दिने आगतवान् राहुः। तात्पर्यं पश्यामः, ಯಾವ ದಿನದಂದು ಆಂಜನೇಯನು ಸೂರ್ಯನನ್ನು ಹಿಡಿಯುವುದಕ್ಕೆ ಹಾರಿದ್ದನೋ ಅದೇ ದಿನದಂದು ರಾಹುವು ಸೂರ್ಯನನ್ನು ಹಿಡಿಯಲು ಬಯಸಿದನು. ಪಶ್ಯತು ವ್ಯಾಕರಣವಿಚಾರः ಭಾಸ್ಕರः ಅಸ್ಯ सूर्यः दिवाकरः दिनकरः इत्यादि ही प्लस एषः ह्येषः एण् सन्धिः एवं वर्तते. अग्रे गच्छामः. नाम राहुः अपि तस्मिन्नेव सन्दर्भे आगतवान्. अग्रे किम् अभवत् इति अग्रिम अवधौ पश्यामः. आरम्भे एव उक्तवान् मारुतेः महिमा अवधिद्वयम् अस्ति. प्रथम अवधौ एतावान् विषयः पाठितः, अग्रिमविचारः अग्रिम अवधौ पाठ्यते. समीचीनं. पाठितस्य विषयस्य दृढीकरणार्थं क्रियाकलापः प्रियछात्राः पश्यन्तु सम्यक् संयोजयत. एवमस्ति अविभागः आविभागः. पश्यतु भास्करः भार्या जनकः शिशुः इति अविभागे प्रदत्तमस्ति. अत्र भास्करः सूर्यः, भार्या पत्नी, जनकः उत्तरं किम् अस्य पिता इति उत्तरं, शिशुः अस्य उत्तरं किम् अर्भकः. समीचीनम्. एवं समानार्थकपदानि अवश्यं मनसि निधाय उत्तरं लेखनीयं. ज्ञातं खलु. अर्भकः नाम शिशोः समानार्थकपदं. क्रियाकलापस्य द्वितीयः भागः सन्धेः विचारः. पश्यतु ही प्लस एषः ह्येषः. अत्र कः सन्धिः? एण् सन्धिः वर्तते. एवमेव अन्यत् उदाहरणं पश्यामः. प्रियछात्राः पश्यन्तु वियोगात् प्लस च इति दत्तं. चिन्तयतु उत्तरं किं स्यात्? चिन्तयन्तु. हाँ, समीचीनं. भवतां चिन्तनं सम्यगस्ति. वियोगाच्च अत्र सन्धिः स्तुत्वसन्धिः वर्तते. बहु समीचीनम्. अग्रे कस्यचित् छात्रस्य अवयवाः प्रदत्ताः, पार्श्वे पदानि दत्तानि. कानि कानि पदानि? शिरः, पादः, कण्ठः, कटिः, भुजः, करः, ऊरुः, नेत्रम्. एवं विविधानि पदानि दत्तानि. इदानीं पश्यामः एकम् अवयवम् उद्दिश्य एतत् पदं प्रयुज्यते इति इदानीं परिचयः कार्यते. पश्यन्तु अस्य किम् इति नाम? शिरः. समीचीनम्. अस्य किम् इति नाम? अस्य अवयवस्य? बहु समीचीनं. नेत्रमिति कथ्यते. नयनस्य किम् अन्यत् पदं? नेत्रं. बहु समीचीनम्. अस्य किम् इति कथ्यते? कण्ठः, विषकण्ठः, नीलकण्ठः इति प्रसिद्धः खलु. समीचीनम्. एवं भुजः इति कथ्यते. किमिति कथ्यते? भुजः इति कथ्यते. बहु समीचीनं. करः. पश्यतु प्रियछात्राः, पूर्वं करः इति ज्ञातव्यमस्ति, अनन्तरं कटिः इति ज्ञातव्यं. समीचीनं. तत्र पदयोः व्यत्यस्तमस्ति. पूर्वं करः, अनन्तरं कटिः. इदानीम् ऊरुः इति कथ्यते. अस्य अवयवस्य किम् इति नाम? ऊरुः इति नाम. अन्यदेकं पदम् अवशिष्टं. समीचीनं. पादः इति कथ्यते. एवं एकस्य छात्रस्य अवयवानां नामानि ज्ञातानि. नाम सर्वेषां शरीराणां तत्र अवयवाः एवं भवन्ति. अवयवानां नामानि
अत्र प्रदर्शितानि। गृहकार्यं प्रियछात्राः दशवाक्यैः उत्तरं लिखत। हनुमतः जननं बाल्यवृत्तान्तञ्च लिखत। एवं वाल्मीकेः कविकृतिविषये लिखत। न चोरहार्यं न च राजहार्यं न भ्रातृभाज्यं न च भारकारी व्यये कृते वर्धत एव नित्यं विद्याधनं सर्वधनप्रधानम् पिबन्ति नद्यः स्वयमेव नाम्भः स्वयं न खादन्ति फलानि वृक्षाः नादन्ति सस्यं खलु वारिवाहाः परोपकाराय सतां विभूतिः क्षारं जलं वारिमुचः पिबन्ति तदेव कृत्वा मधुरं वमन्ति सन्तस्तथा दुर्जनदुर्वचांसि पीत्वा च सूक्तानि समुत्किरन्ति आदित्यचन्द्रावनलानिलौ च द्यौर्भूमिरापो हृदयं यमश्च अहश्च रात्रिश्च उभे च सन्ध्ये धर्मश्च जानाति नरस्य वृत्तम् सुखस्य दुःखस्य न कोऽपि दाता परो ददातीति कुबुद्धिरेषा अहङ्करोमीति वृथाभिमानः स्वकर्मसूत्रग्रथितो हि लोकः। एवं गृहकार्यं दत्तमस्ति। प्रियछात्राः, एवं वयं रामायणाधारित मारुतेः महिमा इति पद्यभागम् अवलोकितवन्तः। अत्र अवधिद्वयम् अस्ति। प्रथम अवधौ एते श्लोकाः अस्माभिः अवलोकिताः। एवं व्याकरण अंशान् मनसि निधाय पद्यस्य अर्थावगमनं भवति चेत् भाषासामर्थ्यं वर्धते, संस्कृतविषये आसक्तिः वर्धते। वयं प्रीत्या संस्कृतं पठामः, समाजे सामरस्यम् आनयामः, भावैक्यं सिद्ध्यति। अतः संस्कृतं पठामः इत्युक्त्वा सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। नमांसि, प्रणामाः, धन्यवादः। शुभं भवतु।